परीक्षा पे चर्चा इति कार्यक्रमस्य अद्य सप्तमं संस्करणं। प्रधानमंत्री मोदी देशस्य छात्र-छात्राभिः अभिभावकैः शिक्षकैः सह करिष्यति संवादं। परीक्षायाः उद्विग्नता निग्रहणार्थं चर्चयिष्यति प्रधानमंत्री। राष्ट्रीय जनता दलस्य अध्यक्षः पूर्व रेलमन्त्री च लालू प्रसादः अद्य पटनानगरे प्रवर्तननिदेशालयीयान् प्रश्नान् सम्मुखीकुर्यात्। भूमिं स्वीकृत्य रेलविभागे वृत्तिप्रदातृवञ्चनम् आलक्ष्य भवेयुः प्रश्नाः। शङ्खनादेन सह आरब्धः भवेत् बीटिंग रिट्रीट इति समारोहः। राष्ट्रपतेः प्रधानमन्त्रिणः उपस्थितौ सेनात्रयस्य केन्द्रीय सशस्त्र आरक्षिबलस्य च वाद्यवृन्दानि वादयेयुः स्वदेशी संगीतध्वनिः। जॉर्डन इत्यत्र नभोयन्त्रीये आक्रमणे 3 संयुक्तराज्यामेरिकीयाः सैनिकाः मृताः, 34 च व्रणिताः। बाइडेन इत्येषः आक्रमणाय ईरान स्थितसमूहान् आक्षिप्तवान्। 19 वर्षदेशीयानां क्रीडावर्गे क्रिकेट विश्वचषक प्रतियोगितायां शीर्ष 6 प्राप्तवत् भारतम्। सामूहिकस्पर्धायाः अन्तिमचक्रे संयुक्तराज्यामेरिकाम् 1,200 धावनाङ्कैः पराजितम्। अभिवादये, अहमस्मि गवीशद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। छात्रैः सह प्रधानमन्त्रिणः नरेन्द्रमोदिनः लोकप्रियस्य परीक्षा पे चर्चा इति संवादकार्यक्रमस्य आयोजनम् अद्य नवदिल्ल्याः भारतमण्डपम् इत्यत्र आयोज्यते। एतस्मिन् कार्यक्रमे प्रधानमन्त्री छात्रैः सह शिक्षकैः अभिभावकैः च अपि संवादं कुर्यात्। परीक्षा पे चर्चा इति कार्यक्रमार्थम् एतद्वारं समग्रे देशे अत्यन्तम् उत्साहः दृश्यते। सपादद्विकोट्यधिकैः छात्रैः शिक्षकैः अभिभावकैः च कार्यक्रमे सहभागाय पञ्जीयनं कारितम् अस्ति। छात्राणां विश्वासः अस्ति यत् परीक्षा पे चर्चा इति कार्यक्रमद्वारा परीक्षायै आत्मविश्वासः जागर्ति, परीक्षायै उद्विग्नता समाप्ता भवति, अथ परीक्षायोद्धिवत् अनुभवः भवति इति। ध्यातव्यमस्ति यत् एषः कार्यक्रमः 18अधिक-2000 प्रारब्धः आसीत्। ऐषमः च 7मं संस्करणम् आयोज्यते। परीक्षा पे चर्चा इति कार्यक्रमविषये केन्द्रीय शिक्षा मंत्री धर्मेन्द्र प्रधानः एक्स इति सञ्चारपटले लिखितवान् यत् प्राइम वीडियोस् इत्यत्र अपि जनाः अलेक्सा यन्त्रम् आदिश्य परीक्षा पे चर्चा इति कार्यक्रमं द्रष्टुं शक्नुवन्ति इति। 75तमस्य गणतन्त्रदिवससमारोहस्य समापनस्य प्रतीकत्वेन बीटिंग द रिट्रीट इति समारोहस्य आयोजनम् अद्य नवदिल्ल्यां विजयचौक इति स्थले भविष्यति। भारतीय थलसेना, भारतीय नौसेना, भारतीय वायुसेना, केन्द्रीय सशस्त्रबलं चेत्यादीनां संगीतवृन्दानि देशस्य प्रतिष्ठितदर्शकानां समक्षं 31 मधुरभारतीयध्वनयः वादयिष्यन्ति। अस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडवर्यः, प्रधानमन्त्री नरेन्द्रमोदी, रक्षामन्त्री राजनाथसिंहः, अन्ये केन्द्रीयमन्त्रिणः, वरिष्ठाधिकारिणः, सामान्यजनाः च उपस्थिताः भविष्यन्ति। समारोहस्य आरम्भः सामूहिकवाद्यवृन्देन शङ्खनाद इत्यनेन सह भविष्यति। ततः च वीर भारतम, संगमदूर, देशों का सरताज भारत, भागीरथी, अर्जुन प्रभृति ध्वनयः प्रस्तोष्यन्ते। सीएपीएफ वाद्यवृन्दं भारत के जवान विजय भारत इत्यनयोः संगीतं वादयेत्। उपराष्ट्रपतिः जगदीप धनखडः महाराष्ट्र विधानसभा भवने आयोजिते अखिल भारतीय पीठासीनाधिकारी सम्मेलनस्य समापनसत्रं समबोधयत्। उपराष्ट्रपतिः तत्र संसदः गरिमसंरक्षणाय सबलं प्रतिपादितवान्। अथ उक्तवान् यत् संसदि विधानमण्डलेषु च चर्चाः संवादाः भवितव्याः, न तु कोलाहलः।
राज्यसभायाः सभापतिः धनखडवर्यः उक्तवान् यत् पीठासीनाधिकारिरूपेण लोकतान्त्रिकव्यवस्थायाः संरक्षणम् अस्माकं दायित्वं भवति। It is our bounden duty, and it is the first bounden duty, because other duties cannot be performed unless this duty is performed. And that duty is, we must emphasize the importance of discipline and decorum in our legislative bodies. We need to remind the members of our houses constantly, they are not individuals alone. Their agenda can't be personal, political alone. They are flag bearers of the hopes and aspirations of the people. They have been elected by the people to work diligently to achieve the common good of society. तत्रैव अखिल भारतीय पीठासीनाधिकारिणां सम्मेलने उपराष्ट्रपतिः एकं राष्ट्रम् एकं विधानम् इति विषयेण सह अन्येषु प्रकरणेषु अपि चर्चितवान्। सम्मेलनस्य समापनसत्रे लोकसभायाः अध्यक्षः ओम बिरलाः अथ महाराष्ट्र विधानसभायाः अध्यक्षः राहुल नार्वेकरः अपि उपस्थितौ आस्ताम्। One nation, one legislative platform, a dream of the Honorable Prime Minister, is required to be achieved because it will make institutions people-centric. It will bring about much-needed proximity and their involvement. राष्ट्रीय जनता दलस्य अध्यक्षः पूर्व रेलमन्त्री च लालू प्रसाद यादवः अद्य पटनानगरे प्रवर्तननिदेशालयीयान् प्रश्नान् सम्मुखीकरिष्यति। तत्र भूमिं स्वीकृत्य रेलविभागे वृत्तिप्रदातृवञ्चनम् आलक्ष्य एते प्रश्नाः भविष्यन्ति इति आकल्यते। गतदिने मुख्यमन्त्रिपदात् त्यागपत्रप्रदानानन्तरं नीतीशकुमारः उक्तवान् यत् महासंयुतिप्रशासने किमपि सम्यक्तया न प्रचलति। सः उक्तवान् यत् इंडी संयुतौ अपि स्थितिः सम्यक् नास्ति इति। जो नया गठबंधन 1.5 महीना से बनाए थे, 1.5 साल से, तो यहाँ पर भी जो स्थिति इधर आकर के ठीक नहीं लगी है। और जिस तरह से लोगों का दावा हो रहा था, जो इतना मेहनत किया जाता था कि वही लोग ये सब काम कर रहे हैं, वो सब जरा धीरे धीरे लोगों को खराब लग रहा था। तो इसीलिए आज हम लोगों ने दे दिया, अलग हो गए। तत्रैव नीतीशकुमारः पटनास्थिते बिहारराजभवने ह्यः 9मं वारं मुख्यमन्त्रिपदस्य शपथं स्वीकृतवान्। अवधेयं यत् महासंयुतितः बहिः निर्गत्य नीतीशकुमारः ह्यः प्रातः मुख्यमन्त्रिपदात् त्यागपत्रं लिखितवान् आसीत्। अनन्तरं च सायं बिहारराज्यस्य राज्यपालः राजेन्द्र अर्लेकरः नीतीशकुमाराय मुख्यमन्त्रिपदस्य शपथं प्रतिज्ञापितवान्। तत्रैव विजयकुमारसिन्हा अपि राजभवने शपथं स्वीकृतवान्। पटनानगरस्थिते राजभवने तत्रैव सम्राट् चौधरी अपि शपथवचनं स्वीकृतवान्। बिहारराज्यस्य राज्यपालः राजेन्द्र आर्लेकरः सम्राट् चौधरी इत्यस्मै शपथं प्रतिज्ञापितवान्। अयोध्याधाम्नि भगवतः श्रीरामस्य बालस्वरूपस्य दर्शनार्थं भक्तानां सम्मर्दः दृश्यते। अतिशैत्ये अपि देशस्य विभिन्नस्थलेभ्यः अयोध्यायां श्रीरामजन्मभूमिमन्दिरे भगवतः दर्शनार्थं जनाः प्राप्नुवन्तः सन्ति। भक्तानां सुरक्षायै विशेषव्यवस्थाः तत्र कृताः सन्ति। अयोध्या भक्तिमयी अस्ति, श्रीरामोद्घोषैः च गुञ्जायमाना अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः ल्योनपो डीएन धुंग्येल इत्यस्मै भूटानस्य विदेशमन्त्रिपदाय नियुक्त्यर्थं शुभकामनाः प्रकटितवान्। सः उक्तवान् यत् सः भारत-भूटान-देशयोः सम्बन्धान् दृढं कर्तुं ल्योनपो धुंग्येलेन सह कार्यं कर्तुं समुत्सुकः अस्ति। ल्योनपो धुंग्येलः पूर्वं भूटानस्य सूचना-सञ्चारमन्त्री आसीत् इति ज्ञायते एव।
जॉर्डन इत्यत्र ईरान समर्थितातङ्किनाम् आक्रमणे संयुक्तराज्य अमेरिका देशस्य सेनायाः 3 सैनिकाः तत्र मृताः, अनेके च व्रणिताः जाताः। संयुक्तराज्य अमेरिकायाः राष्ट्रपतिः जो बाइडेन् एकस्मिन् वक्तव्ये उक्तवान् यत् संयुक्तराज्य अमेरिका देशः आक्रमणकारिणां दायित्वं सुनिश्चितं करिष्यति। राष्ट्रपतिः बाइडेन् इत्येषः ईरान समर्थितजनानाम् आक्रमणविषये उक्तवान्, परम् एतदर्थं कस्यचित् विशेषगुल्मस्य नाम न स्वीकृतवान्। 19-वर्षदेशीयानां क्रीडावर्गे क्रिकेट् विश्वचषकप्रतियोगितायां शीर्ष-6 प्राप्तवत् भारतीयं दलं सामूहिकस्पर्धायाः अन्तिमचक्रे तावत् संयुक्तराज्य अमेरिकाम् एकाधिक-200 धावनाङ्कैः पराजितम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।